गणपतिं हवामहे कविं कवीनामोपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यावतु ॐ श्रीमहासरस्वत्यै नमः वेदवातस्य वर्तनिमुरोर्विश्वस्य बृहतः वेदाये अध्यासते ॐ श्रीवेदपुरुषाय नमः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषा नो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वमुदैत्पुरुषः पादोऽस्येहाभवत्पुनः ततो विश्वं यक्रामत्साशननशने अभि तस्माद्विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत सन्तो अस्य सीताज्यम् ग्रीष्मजिद्भः शरद्धविः तञ्यज्ञम् दर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा यजन्त साध्यर्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषताज्यम् पशूंस्तांश्चक्रे वाजव्यानारण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतरजः सामानिजज्ञिरे छन्दांसि यज्ञिरे तस्माद्यजस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भजादतः गावो ओहजज्ञिरे तस्मात्तस्माज्जात अजावजः यत्पुरुषं यदजः कतिधाव्यकल्पयन् मुखं किमस्य कौ बाहू का ऊरूपादा उच्येते ब्राह्मणो अस्य मुखमासीत् बाहुरा अजन्यः कृतः ऊरु ततस्य यद्वैष्ट्यः पद्भ्यां शूद्रो अजायत चन्द्रमामनसो जातश्चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत
नाभ्या आसीदन्तरिक्षम् श्रीष्णोद्यौः समवर्तत मध्याम् धोभिर्दिशस्रोत्रात् तथा लोकान् अकल्पयन् सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवयद्यज्ञन्तम् वाना अबध्नन् पुरुषम् पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अतो देवा आवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पां सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य यज्ञः सखा तद्विष्णोः परमम् पदम् सदा पश्यन्ति सूरजाः इवीव चक्षुरातम् तत्तविप्रासो विपन्नवो जागृवाम् सस्समिन्धते विष्णोर्यत्परमम् पदम् मदिष्टजापवस्वसो मधारजा इन्द्राय पातवे सुतः रक्षोः विश्वचर्षणिरभिजो निमयो हतम् द्रुणा सधस्थमासदत् परिबोधतमो भवमं हिष्ठो रत्र हन्तमः परशिराधो मघोना अभ्यर्ष महानाम् देवानाम् भीतिमन्धसा अभिवाजमुतश्रवाः त्वामच्छाचरामसि तदिदर्थम् दिवे दिवे निन्दोत्वेन आशसाः पुनातीते परिसृतम् सोमम् सूर्यस्य दुहिता वारेण शश्वतातना तमीमण्वीः समर्य आगृह्णन्ति योषणोदश स्वसा नः पार्ये दिवि तमीम् हिन्वन्त्यग्रुबोधमन्ति वा कुरन् धृतिम् त्रिधातु वारणम् मधु एवमज्ञा आहुत श्रीणन्ति हेन पश्यशुम् सोममिन्द्रायपातवे अस्येदिन्द्रो मतेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मम्भते पवस्वदेव वीरते पवित्रम् सोमरम् ह्या इन्द्रमिन्दो वृषावीश आवच्च स्वमहिप्सरो वृषेन्दोद्युम्नवत्तमः आयोनिम् धर्णसि सदः अधुक्षतप्रियम् मधुधारा सुतस्य वेधसाः अपोवसिष्टसुक्रतुः महान्तम् त्वामहीरन्वापो अर्षन्ति सिन्धवः
यद्गोभिर्वासयिष्यसे समुद्रो अप्सुमामृजेऽविष्टम्भो तरुणो दिवः सोमः पवित्रे अस्मयुः अचिक्रतद्वृषा हरिर्महान्मित्रो न दर्शतः संसूर्येण रोचते गिरस्त इन्दपोजसामर्मृज्यन्ते अपस्युवः याभिर्मदाय शुम्भासे तन्त्वामदाय घृष्वायवुलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मध्वः पवस्वधारय पर्जन्यो वृष्टिमाङ्गीव दोषा इन्दो नृषा अस्य श्वसा वाजसा उत आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवीरीवधीयते अभिद्रोणान्यासदम् एष देवो विपाकृतो तिह्वरांसि धावति पवमानो अदाभ्यः एष देवो विपन्नुभिः पवमानरतायुभिः हरिर्वाजाय मृज्यते एष विश्वा निवार्याशो रोयन्निवसत्त्वाभिः पवमानस्य शासति एष देवो रथर्यति पवमानो दशस्यति आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टो तोपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवम् विधावति तिरोरजांसि धारय पवमानः कनिक्रदत् एष दिवम् व्यासरत्तिरोरजांसि स्पृतः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षति एष उस्य पूर्वव्रतो जज्ञानो जनयन्निषाः धारयापवते सुतः सोमजेषि च पवमानमहिश्रवः अथा नो वस्य संस्कृति समाज्योतिः सना स्वा अर्विश्वा च सोमसौभगा अथा नो वस्य संस्कृति सना दक्षमुतक्रतुमप सोममृधो जहि अथा नो वस्य संस्कृति परीतारः पुनीत न सोममिन्द्राय पातवे अथा नो वस्य संस्कृति त्वं सूर्ये न आभजत वक्रत्वातभूतिभिः अथा नो वस्य संस्कृति तवक्रत्वातभूतिभर्जोक्पश्चेर्वसूर्यम् अथा नो वस्य संस्कृति अभ्यर्षस्वायुधसो मद्विबर्हसं रयिम् अथा नो वस्य संस्कृति अभ्या अर्षान पच्युतो रयिं समत्सु सा सहि अथा नो वस्य संस्कृति त्वां यज्ञैरविवृधं तव मानविधर्मणि अथा नो वस्य संस्कृति रयिन्नश्चित्रमश्विनमिन्दो विश्वायुमाभर
अथा नोवस्य संस्कृति मिद्धो विश्वतस्पतिः पवमानो विराजति प्रीणन् रशाकनिक्रदत् तनो न पात् पवमानः शृङ्गे शिशानो अर्षति अन्तरिक्षेण रारजत् क्रीडेन्यः पवमानो रजिर्विराजति द्युमान् मथोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरिः देवेषु देव ईयते उदातैर्जिहते बृहद्वारो देवैर्हिरण्ययैः पवमानेन सुष्टुताः सुशिल्पे बृहति महे पवमानो वृषण्यति नक्तोषासा न दर्शते उभा देवा नृचक्षसा होता रादेव्या भुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीला मही इमन्नो यज्ञमागमन्ति स्रो देवीः सुपेशसः ष्टारमग्रजाम् गोपाम् पुरोजावा न बाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिम् पवमानमध्वा समन्थिधारया सहस्रावर्षम् हरितम् भ्राजमानम् हिरण्ययम् विश्वे देवा स्वाहा कृतिम् तव मानस्यागता वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः सोमधारया वृषा अपवस्व देवयुः अव्यो वारेष्वस्मयुः अभित्यम् मद्यम् मदमिन्दविन्द्र इति क्षर अभिवाजिनो अर्वतः अभित्यम् पूर्व्यम् मदम् सुवानो अर्षपवित्र अभिवाजमुतश्रवाः अनुद्रप्सा सगिन्दव आपो न प्रवतासरन् नानागिन्द्रवाशत यमत्यमिव वाजिनम् व्रजन्ति जोषणो दश वने क्रीडन्तमत्यभिम् अङ्गोभिर्वृषणम् रसम्मदाय देववीतये सुतम्भराय संसृज देवो देवा यथा रगेन्द्राय पवते सुतः पयो यदस्य पीपयत् आत्मा यज्ञस्य रंह्या सुष्वाणः पवते सुतः रत्नन्निपाति काव्यम् एवा पुनानयिन्द्रयुर्मदम् मदिष्ठवीतये गुहाचिद्दधिषे गिराः अधर्घ्रमिन्दवः पथा धन्मन् धृतस्य सुश्रियाः इदानास्य योजनम् प्रधारामध्वो अग्रिजो मशीरपो विगाहते हविर्हविष्युवन्द्याः प्रयुजो वाचो अग्रिजो वृषावचक्रदध्वने सद्माभिसत्यो अध्वरः पर्यत्काव्या कविर्नृम्णावसा नो अर्षति स्वर्वाजे शीर्षासति
पवमानो अभिस्पृथो विशोराजे एव सीदति यदि मृण्वन्ति भेधसाः अव्यो वारे परिप्रियो हरिर्वनेषु सीदति रेभो वनुष्यते वती स वायुमिन्द्रमश्विना साकं मदेन गच्छति रणायो अस्य धर्मभिः आमित्रावरुणाभगं मध्वः पवन्त ऊर्मयः इदाना अस्य शक्माभिः अस्मभ्यं रोदसी रयिं मध्वो वाजस्य सातये श्रवो वसूनि सञ्जीतम् सोमा अभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तो अस्य वीर्यम् नादासश्च मोषतो गच्छन्तो वाजुमश्विना तेनोधान्तु सुवीर्यम् इन्द्रस्य सोमराधसे पुनानोहार्दिचोदय ऋतस्य योनिमासदम् नृजन्ति त्वादशक्षिपो हिन्वन्ति सप्तधीतयः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकं सृजानमतिवेश्याः सङ्गोभिर्वासयामसि पुनानः कलशेष्वावस्त्राण्यरुषो हरिः परिगव्यान्यव्यत मघो न आपवस्वनो जहि विश्वा अपद्विषाः किन्दो सखा यमावीश वृष्ट्यं दिवः परिस्रवद्युम्नं पृथिव्या अधि महो नः सोमपृत्सुधाः नृचक्षसन्त्वा वयमिन्द्रपीतं स्वर्विदम् क्षेमहि प्रजामिषम् परिप्रिया दिवः कविर्वजांसि नप्योर्हितः स्वानो याति कविक्रतुः प्रप्रक्षया यपन्या स्वे जना यजुष्टो अद्रुहे ीत्यर्षजनिष्ठया स सोनर्मातरा सुचर्जातो जाते आरोचयत् महान्महीर्तावृथा स सप्तधीतिभिर्हितो नद्यो अजिन्वतद्रुहाः या एकमक्षेवा वृधुः ता अभिसन्तमस्त्रितं महेयुवा न वादधुः इन्दोमिन्द्रतवव्रते अभिवन्निरवर्त्यः सप्त पश्यति वावाहिः त्रिदेवीरतर्पयत् अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः नूरं व्यासेन वीयसे सूक्ताय साधया पथः रत्नवद्रोचया रुचाः पवमानमहिश्रभोगामश्वं रासि वीरवत् तदा मेधां सना स्वाहा स्वानासो रथा इवार्वन्तो न श्रवस्य वः सोमासो रागे अक्रमुः नानासो रथा इव दधन् विरेगभस्त्योः धरा सकारिणामिव राजा नो नः प्रशस्तिभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः प
परिसुवाना सगिन्दा गोमदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनन्त उषसो भगम् सुरा अण्वं वितन्वते अपद्वारा अवतीनां रत्नार्ण्वन्ति कारवाः विष्णो हरस आयवः समीचीना स आसते होता हरः सप्तजामयः पदमेकस्य पिप्रतः नाभानाभिन्न आददे चक्षुश्चित्सूर्ये स च कवेरपत्यवादूहे अभिप्रियादिवस्पदमद्भर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा उपास्मै गायता नरः पवमाना एन्दवे अभिदेवां यक्षते अभिते मधुनापयोधर्वाणो अशिश्रयुः देवं देवाय देवयो स नः पवस्वशङ्गवे शञ्जनायशमर्वते शङ्ग्राजन्नोषादीभ्यः बभ्रवेणुस्वतवसे ऋणाय दिविस्पृशे सोमाय गाथमर्चत हस्तच्युतेभिरद्रेभिः सुतं सोमं पुनीतन मथावाधावता मधु नमसेदुपसीद तदग्नेदभिश्रीणीतन इन्दुमिन्द्रेदधातन अमित्कः वितर्षटिः पवस्वसो नशङ्गवे देवेभ्यो अनुकामकृत् इन्द्राय सोमपात वेमदाय परिशिच्यसे नस्किन्मनसस्पतिः पवमानसुवीर्यं रयिं सोमरिरीहिनः इन्द्रविन्द्रेण नो युजा सोमा असृग्रमिन्दवस्सुता ऋतस्य सादने इन्द्राय मधुमत्तमाः अभिविप्रा अनोशतगावो वत्सन्न मातरः इन्द्रं सोमस्य पीतये मदत्युक्षेति सादने सिन्धो दूर्माविपश्चित् सोमो गौरे अधिश्रितः दिवो नाभाविचक्षणोऽब्जो वारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वाङ्गन्तः पवित्र आहीतः तमिन्दुः परीशस्वजे प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि जिन्द्रम् कोशम् मधुश्च्युतम् नित्यस्तोत्रो वनस्पतिर्धेनावन्तः स वर्दुघाः मानो मानुषायुगा अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्षति विप्रस्य धारया कविः पापवमानधारय रयिं सहस्रवर्चसम् अस्मे इन्दो स्वाभुवम्
नमः पुनानो अर्षति सहस्रधारो अत्याभिः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रजायत सुष्वाणम् देववीतये पवन्ते वाजसातये सोमाः सहस्रपायसः ऋणानादेववीतये उत नो वाजसातये पवस्व बृहतीरिषाः युमदिन्दो सुवीर्यम् तेन सहस्रिणम् रयिम् पवन्तामा सुवीर्यम् सुवाना देवा स इन्दवः अत्यागिजानान हेतृभिरसृग्रम् वाजसातये पिवानवव्यमाशवः वाश्रा अर्षन्तीन्दवोभिवत्सन्नधेनवः धन्विरेगभस्त्योः जुष्ट इन्द्राय मत्सरः पवमानकनिक्रदत् विश्वा अपद्विषो यहि नवघ्रन्तो अराह्णः पवमानाः स्वदृशाः यो नावृतस्य सीदत परिप्राशिष्य तत्कविः सिन्धोरूर्मावधिश्रितः कारम् बिभ्रत्पुरःस्पृहम् किरायदीसबन्धवः पञ्चव्राता अपश्यवाः निष्कृण्वन्ति धर्मसिम् आदस्य शुष्मिणो रसे विश्वे देवा अमत्सत यदि गोभिर्वसायते ऋणानो विधावति जहच्छर्याणितान्वा अत्रा संजिघ्रते युजा दप्तेभिर्यो विवस्वतः शुभ्रो न वा मृजे युवा गाः कृण्वानो न निर्णिजम् अतिश्रितीतिरश्चता कव्याजिगात्यन्व्या वग्नमीयर्तिजं विदे अभिक्षपः समग्मतमर्जयन्ति ऋषस्पतिम् पृष्ठा गृह्णत वाजिनः परे दिव्यानि मर्म्रे शद्विश्वानि सोमपार्थिवा वसूनि याह्यस्मयुः जायात्यन्व्याशूरोरथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरोधि जायते बृहते देवतातये यत्रामृता स आसते एष हितो विनीयतेऽन्तःशुभ्रावतापथा यदि तुञ्जन्ति भूर्णयः एष शृङ्गाणि दोधु वक्षिषीते यूर्थ्यो को वृषा नृम्ना दधा नवोजसा एष रुक्मिभिरीयते वाजे शुभ्रेभिरंशुभिः ततः सिन्धूनां भवन् एष वसूनिपिब्दना परुषाय जिवाङ्गलि अपशादेषु गच्छति एतम् रेजन्ति मर्जमुपद्रोणेष्वाजवाः ऋचक्राणम् बहीरिषाः एतमुत्यन्दशक्षिपो वृजन्ति सप्तधीतयाः स्वायुधम् मदिन्तमम् प्रते सोतरवोण्यो ओरसम्मदाय घृष्वये सर्गो न तक्तेतशः कृत्वा दक्षस्य रथ्यमपोवसा नमन्धसा गोषामण्वेषु सश्चिम अनप्तमप्सु दुष्परं सोमम् पवित्र आसृज मुनीहीन्द्राय पातवे प्रपूनानस्य चेतसा सोमः पवित्रे अर्षति कृत्वा सधस्थवासदत्
प्रत्वानमो अभिरिन्द भगिन्द्र सोमा असृक्षत महेधरायकारिणः पुनानो रूपे अव्यये विश्वा अर्षन्नभिसृजाः शूरो न गोषु तिष्ठति दिवो न सानो पिप्चुषीधारा सुतस्य वेधसाः पृथा पवित्रे अर्षति त्वं सोमविपश्चितं तना पुनान आयुषु अव्यो वारं विधा वसि प्रलिम्नेने वसिन्धवो घ्रन्तो वृत्राणि भूर्णयः सोमा असर्ग्रमाशवाः अभिसुवाना सगिन्दवो वृष्टयः पृथिवीमिव इन्द्रं सोमासो अक्षरन् अत्योर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नं रक्षांसि देवयुः आकलशे एषु धावति पवित्रे परिशिच्यते उक्थैर्यज्ञेषु वर्धते अतित्रे सोमरोचनारोहन्नभ्राजसे दिवम् इष्टं सूर्यन्नचोदयः अभिविप्रा अनोशतमूर्धन्यज्ञस्य कारवाः तथा नाश्चक्षसि प्रियम् तमुत्वा वाजिनन्नरोधिभिर्विप्रा अपश्यवाः मृजन्ति देवतातये मधोर्धारामनुक्षरतीव्रः सधस्तवासदः चारुर्वृताय पीतये परिसुवानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदेषु सर्वथा आसि त्वं यत्प्रस्त्वं कविर्मधुप्रजातमन्धसः मदेषु सर्वथा आसि तव विश्वे सजोषसो देवासः प्रीतिमाशत मदेषु सर्वथा आसि आजो विश्वा निवार्यावसो निहस्तयोर्दधे मदेषु सर्वथा आसि यजिमे रोदसि महि संवातरे वदोहते मदेषु सर्वथा आसि परियो रोदसि बुभे सद्यो वाजेभिरर्षति मदेषु सर्वथा आसि स्वशुष्मे कलशेष्वा पुनानो आचिक्रदत् मदेषु सर्वथा आसि यत्सोमचित्रमुख्यम् दिव्यम् पार्थिवम् वसु तन्नः पुनान आभर युवम् ह्यस्थस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतन्धियः विशा पुनान आयुषस्तनयन्नधि बर्हिषि हरिः संयो निवासदत् अवावशन्तधीतयो वृषभस्याधिरेतसि सोनोर्वत्सस्य मातराः कुविद्वृषण्यन्तीभ्यः पुनानो गर्भमादधत् या शुक्रं दुहते पयः उपशिक्षापतस्थुषो भियसमाधेहि शत्रुषु पवमानविदारयिम् निशत्रोः सोमवृष्ण्यम् निशुष्मन्निवयस्थिर दूरे वा आसतो अन्ति वा प्रकविर्देववीतये व्योवारेभिरर्षति साह्वान् विश्वा अभिस्पृथाः सहिष्माजरितृभ्य आवाजङ्गोमन्तमिन्दति पवमानः सहस्रिणम् परिविश्वा निचेतसा मृषसे पवसे मती स नः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मघवद्भ्यो ध्रुवं रजिम् इषं स्तोत्रभ्य आभर
त्वम् राजे एव सुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुत स वह्निरप्सु दुष्टरो मृज्यमानागभस्त्योः सोमश्चमूषु सीदति रेणुर्मखो नमम् भजुः पवित्रम् सोम गच्छसि दधः स्तोत्रे सुवीर्यम् सोमागिन्द्रा जघृष्वयः मत्सरासस्वर्विदाः प्रवृण्वन्तो अभियुजसुष्वगेवरिबोविदाः स्वयम् स्तोत्रेव यस्कृताः वृथा क्रीडन्तगिन्दवः सजस्थमध्ये कवित् सिन्धोरोर्माव्यक्षरन् एते विश्वा निवार्या पवमाना स आशत हितान सप्त यो रथे आस्मिन् पिशङ्गमिन्दवो दधा तावेन वादिशे यो अस्मभ्यमरा वा रघुर्नरथ्यन्न वन्दधा ताकेतमादिशे शुक्राः पवध्वमर्णसा केतपुत्ते अवीव शङ्काष्ठा वाजिनो अक्रत सतः प्रासा विशम्बतिम् एते सोमा स आशभो रथा अजिपप्रवाजिनः सर्गा सृष्टा अहेशत एते वाता अजिपो रपः पर्जन्यस्येव वृष्टयाः अग्नेरेव भ्रमा वृथा एते पूता विपश्चितः सोमा आसो दध्या शिरः विपाम्या न शुद्धियाः एते मृष्टा अमर्त्याः सश्रवांसो न शश्रवः युयक्षन्तः पथोरजाः एते पृष्ठा निरोधसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमं रजाः कन्तुम् तन्मानमुत्तममनुप्रवत आशत उतेदमुत्तमायम् त्वम् सोमपणिभ्य आवसुगव्यानिधारयः ततन्तन्तोमचिक्रदः सोमा असृग्रमाशवो मधोर्मदस्य धारय अभिविश्वा निकाव्या अनुप्रत्ना स आयवः पदन्नवीयो अक्रमुः ऋचेजानन्दसूर्यम् आपवमाननोभरार्यो अदाशुशोगयम् कृधि प्रजावतीरिषाः अभिसोमा स आयवः पवन्ते मद्यम् मदम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्णसर्दधा न इन्द्रियम् रसम् सुवीरो अभिषस्तिपाः इन्द्राय सोमपवसे देवेभ्यः सधवाद्याः इन्दो वाजम् शिशाससि तस्य पीत्वा मदा नामिन्द्रो वृत्राण्यप्रति जघन जघन च नु सोमासो अधन्विषः पवमाना स गिन्दवः श्रीणानाक्सुमृञ्जत अभिगावो अधन्विषुरापो न प्रवतायतीः पुनानागिन्द्रमाशत प्रपवमानधन्वसि सोमेन्द्राय पातवे नृभिर्यतो विनीयसे
त्वं सो मनुमाद नः पवस्व दर्शनी सहे स्वस्तिर्यो अनुमाद्याः इन्दो यदद्रेभिः सुतः पवित्रम् परिधावसि अरविन्द्रस्य धाम्ने पवस्ववृत्रहन्तमोत्थेभिरनुमाद्याः पुतिः पावको अद्भूतः पुतिः पावकमुच्यते सोमः सुतस्य मध्वाः देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्यः पीतगे हरे वरुद्भ्यो वाजवे मदाः पवमानधियाशितो ओभियो निङ्कनित्रदत् धर्मणा वायुमावीश सन्देवैश्वभते वृषा कविर्यो नावधिप्रियः वृत्रः देववीतमः विश्वारूपाण्या विशन्तु नानो यातिहर्यतः यत्रावृता स आसते अरुषो जनयन् गिरः सोमः पवत आयुषक् इन्द्रम् गच्छन् कविक्रतुः आपवस्वमदिन्दमपवित्रम् धारया कवे अर्कस्य योनिवासदम् तमवृक्षन्तवाजिनमुपस्थे अदितेरधि विप्रासो अन्व्याधिया तङ्गावो अभ्यनोशतसहस्रधारमक्षयितम् इन्दुम् धर्तारवादिवः तम् मेधाम् मेधया कन्पवमानमधिद्यवी धन्नसिम्भूरिधायसम् तमह्यन्भुरिजोऽर्ध्या संवसानुम् विवस्वतः पतिम् वाचो अदाभ्यम् तम् सा नावधिजामयो हरिम् हिन्वन्त्यद्रिभिः हर्यतम् भूरिचक्षसम् तम् पाहिन्वन्ति वेधसः पवमानगिरावृधम् इन्दविन्द्रायमत्सरम् कविरभिष्टूतः पवित्रे अधीतोषते मानोघ्रन्नपसृधाः एष इन्द्राय वायवे स्वर्ग्यत्परिषिच्यते पवित्रे दक्षसाधनः एष नृभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमो वने एषु विश्ववित् एष कव्युरचक्रतत्पवमानो हिरण्ययुः इन्दुः सत्राजिदस्त्रुतः एष सूर्ये एण हासते पवमानो अधिद्यवी पवित्रे मत्सरो मदाः एष शुष्म्यासिष्यतन्तरिक्षे वृषा हरिः पुनानगिन्दुरिन्द्रमा एष वाजीहितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारम् विधावति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विष्टाधामान्याविशन् एष देवश्चोभायते धियो नावमर्त्यः पुत्रः देववीतमः एष वृषाकनिक्रदद्दशभिर्जामिभिर्यतः अभिद्रोणानिधावति एष सूर्यमरोचगत्पवमानो वितर्षणिः विश्वाधामानि विश्ववित् एष शुष्म्यदाभ्यः सोमः पुनानो अर्षति देवावीरघशंसः प्रास्य धारा अक्षरम् मृष्णः सुतस्योजसा देवाम् अनुप्रभूषतः सप्तिम् व्रजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्व्यज्ञानमुख्यम् उषः आसो मतानीते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसो निसञ्जयन्तवस्वसो मधारया
किन्द्वेषांसि सध्यक् रक्षासु नो अररुषस्वनाथनस्य कस्यचित् मिदो यत्र मुमुत्महे एन्दोपार्थिवम् रयिम् दिव्यम् तपस्वधारय द्युवन्तम् शुष्ममाभर अस्य शुष्मिणो वृथा अपवित्रे अक्षरन् नानो वाचमिष्यति इन्दुर्हिजानः सोत्रभिर्मृज्यमा नः कनिक्रदत् यत्ति भग्नमिन्द्रियम् आनः शुष्मम् दृशाह्यम् वीरवन्तम् पुरःस्पृहम् पवस्वसोऽवधारय सोमो अतिधारया पवमानो असिष्यदत् अभिद्रोणा अन्यासदम् अप्सु त्वा मधुमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दविन्द्राय पीतये सुनोता मधुमत्तमम् सोममिन्द्राय वज्रिणे चारुम् श्रद्धाय मत्सरम् सोमा सस्वाध्या अपवमानासो अक्रमुः अयम् कृण्वन्ति चेतनम् दिवस्पृथिव्या अधिभवे इन्दोद्यम् न वर्धनः भवा वाजानाम् पतिः तुभ्यम् वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्यायस्वसमेतु ते विश्वतः सोमवृष्ण्यम् भवा वाजस्य सङ्गथे तुभ्यम् गावो घृतम् पयो बभ्रो दुःक्रे अक्षीतम् वर्षिष्ठे अधिसानवि स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दोऽसखि त्वमुष्मसि सोमा सोमदच्युतश्रवसे नो मघो नाः सुता विदथे अक्रमुः आदीन्द्रितस्य जोषणो हरिम् हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदीम् हंसो यथा अगणम् विश्वस्यावीव सन्मतिम् अत्यो न गोभिरज्यते उभे सोमावचाकाशन् मृगो न तक्तो अर्षसि सीदन् मृतस्य यो निमा अभिगावो अनुशतयोषाचारमिव प्रियम् अगन्नादियथा अहितम् असस्मेधे हिद्युमद्यशो मघवद्भ्यश्च मह्यम् च सनिम् मेधामुतश्रवाः सोमासो विपश्चितोपान्नगिन्त्योर्मयः पनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रारतस्य धारया वाजम् गोमन्तमक्षरन् सुता इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमार्षम् विविष्टावे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः हरिरेति कनिक्रदत् अभिब्रह्मीरनोशतयह्वीर्तस्य मातराः मृज्यन्ते दिवशिशुम् नागः स मुद्राश्चतुरोऽस्मभ्यम् सोमविश्वताः आपवस्वसहस्रिणाः रसो वानो धारयातनेन्दुर्हिन्वानो अर्षति रजदृढाव्योजसा सुत इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णावे वृषाणम् वृषाभिर्यतम् सन्वन्ति सोममद्रिभिः
दुहन्ति शक्मानापयाः भुवत्त्रितस्य मर्जो भवदिन्द्रायमत्सरः संरूपैरज्यते हरिः अभिवृतस्य विष्टपम् दुहते वृष्णीमातरः चारु प्रियतमम् हविः समे नमःता युमा गिरो अर्षन्ति सस्रुताः धेनोर्वाश्रो आवीवशत् आनः पवस्वधारजापवमानरयुम् पृथुम् यजाज्योतर्विदासीनः इन्दो समुद्रमीङ्खय पवस्व विश्वमेजय राजो धत्ता नवोजसा त्वया वीरेण वीरवोभिश्चामृतम् गतः क्षराणो अभिवार्यम् प्रवाचमिन्दुरिश्च तिशा आसंवाचसा ऋषिः कृता वेदान आयुधा तङ्गेर्भिर्वाचमेङ्खजम् तु नानम् वा आसयामसि सोमञ्जनस्य गोपतिम् विश्वायस्य व्रते जनो राधारधर्मणस्पतेः पुनानस्य प्रभुवासोः असर्जिरच्छो यथा पवित्रे चम्बो सुतः काष्मन् वाजीन्यक्रमीत् सवह्निः सोमजाग्रभिः पवस्वदेव वीरति अभिकोशम् मधुश्च्युतम् स नो ज्योतींसि पूर्व्यपवमानविरोचय क्रत्वे दक्षायनो हिनो शुम्भमानर्तायुभिर्नृत्यमा नो गभस्त्योः पवते वारे अव्यये सविश्वा दाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्षा आदिवःस्पृष्टमश्वजुर्गव्यजः सोमरोहसि वीरयुश्च वसस्पते ससुतः पीतके वृषा सोमः पवित्रे हर्षति विघ्नम् रक्षांसि देवयुः स पवित्रे विचक्षणो हरिर्हर्षति धर्मसिः अभियोनिङ्कनिक्रदत् स वाजीरोचनादिवः पवमानो विधावति क्षोहावारमव्ययम् सत्रितस्याधिसाना विपवमानो अरोचयत् जामिभिः सूर्यम् सः समृत्तः वृषा सुतो वारिभो विददाभ्यः सोमो वाजमिवासरत् स देवः कविनेशितो ओभिद्रोणानिधावति इन्दुरिन्द्राय मम्भना शुस्य वृषारथो यो वारेभिरर्षति गच्छन् वाजम् सहस्रिणम् एतन्त्रितस्य जोषणो हरिम् हृन्वञ्जद्रीभिः इन्दुमिन्द्राय पीतये एतन्त्यम् हरितो दश मर्मृजन्ते अपश्युवाः याभर्मदा यशुम्भते एष स मानुषीश्वाश्चेनो न भिक्षुषीदति गच्छन् जारो न योषितम् एष स मध्योरसोपतिष्ठे दिवः शिशुः यतिम् दुर्वारमावीशत् एष स पीतये सुतो हरिरर्षति धर्नसिः क्रन्दन्योनिमभिप्रियम्
आशुरर्षबृहन्मते परिप्रियेण धाम्ना चतत्रा देवागिति ब्रवन् परिष्कृण्वन्न निष्कृतम् जना यजातयन्निशाः वृष्टिम् दिवः परिस्रव जुतगे एति पवित्र आत्तिषिन्दधा नभोजसा विचक्षा नो विरोचयन् अयम् स यो दिवस्परिरघुजामा पवित्र आ सिन्धोर्मा व्यक्षरत् आविवासम् परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधु समीचीना आनोषत हरिम् हिन्वन्त्यद्रिभिः यो नावृतस्य सीदत नानो अक्रमेदभिविश्वामृधो वितर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनीमरुणोरुहद्गमदिन्द्रम् वृषा आसुतः ध्रुवे सदासि सीदति नूनो रयम् महामिन्दोऽस्मभ्यम् सोमविश्वताः आपवस्वसहस्रिणम् विश्वा सोमपवमानद्युम्नानीन्दवाभर विदाः सहस्रिणीरिषाः सनः पुनान आभररयिम् स्तोत्रे सुवीर्यम् यदितुर्वर्धजागिराः पुनानगिन्दवाभर सोमद्विपर्ह संरयिम् कृशन्निन्दो न मुख्यम् प्रये गावो न भूर्न यत्त्वेषा अजासो अक्रमुः ध्रन्तः कृष्णामपत्वचम् सुवितस्य मनामहेति सेतुम् दुराव्यम् साह्वां सोदस्योमौ व्रतम् शृण्वे वृष्टेरीव स्वनः पवमानस्य शुष्पिणाः चलन्ति विद्युतो दिवि आपवस्वमहेमिषङ्गोमदिन्दो हिरण्यवत् अश्वावद्वाच वत्सुतः सपवस्वविचर्षण आभशीरोदसीवृण उषा सूर्योदरश्मिभिः परेणः शर्मयन्त्याधारया सोमविश्वताः सरा रसेव विष्टपम् जनयन् रोचनादिवो जनयन् नप्सु सूर्यम् वसा नोगा अपोहरिः एष प्रत्नेन मन्मना देवो देवेभ्यस्परी धारजापवते सुतः वावृधाना यतोर्वये पवन्ते वाजसातये सोमा सहस्रपाजसः भानः प्रत्नमित्वयः पवित्रे परिषिच्यते क्रन्दन् देवाङ्गजीजनत् अभिविश्वा निवार्याभिदेवाङ्गृतावृथाः सोमः पुनानो अर्षति गोमन्नः सोमवीरपदश्वा पद्वाज वत्सुतः पवस्व बृहतीरिषाः यो अत्यजिव भृज्यते गोभिर्मदा आय हर्यतः तङ्गीर्भिर्वा आसयामसि तन्नो विश्वा अपस्युभो गिरः शुम्भन्ति पूर्वथा इन्दुमिन्द्राय पीतये पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्या अतिथेः पवमानविदारयिमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वा जसृत्कलिक्रन्ति पवित्र आ यदक्षारति देवयुः पवस्ववाजसातके विप्रस्य गृणतो वृधे सोमरास्व सुवीर्यम् इन्दो महेतन ऊर्मिन्न बिभ्रदर्शसि अभिदेवा अयास्याः
मतीजुष्टो धियाहितः सोमो अहिन्वे पदावती विप्रस्य धारया कविः अर्यं देवेषु जागृभिः सुतगे एति पवित्र आ सोमो अजाति वितर्षणिः स नः पवस्ववाजगश्चक्राणश्चारु मध्वरम् बर्हिष्माङ्गावीवासति स नोपगा आजवाजवे विप्रवीरः सदा वृधः सोमो देवेश्वाय मत् स नो अद्य वसुत्तगे क्रतुविद्गातु वित्तमः वाजं जेशुश्रवो बृहत् सपवस्वमदायकं रचक्षा देववीतगे इन्दविन्द्राय पीतगे स नो अर्षाभिधूत्या अन्तमिन्द्राय तोषसे देवान् सखिभ्य आवरन् उतत्वा वारुणं भजङ्गोभिरन्मोमदायकम् विनो रागे दुरो वृधि मृत्योपवित्रमक्रमे द्वाजे धुरन्नयामनि इन्दुर्देवेषूपत्यते समे सखायो अस्फरन् वने क्रीडन्तमत्यविम् इन्दुम् नावा आनुषत तया पवस्वधारया जया पीतो विचक्षसे इन्दो स्तोत्रे सुवीर्यम् असृग्रं देववीतगेत्या सकृत्या इव क्षरन्तः पर्वता वृथाः परिष्कृता सगिन्दा भोजोषे एव पित्र्या अवती वायुं सोमा असक्षत एते सोमा सगिन्दवः प्रयस्वन्तश्चमोसुताः इन्द्रं वर्धन्ति कर्मभिः आधा अवता सुहस्तश्चक्रा गृह्णीतमन्थिना गोभिः श्रीणीतमत्सरम् सपवस्वधनञ्जय प्रयन्ताराधा सोमः अस्मभ्यं सोमगातुवित् एतं व्रजन्ति मर्जं पवमानं दशक्षिपाः इन्द्राय मत्सरं मदम् अया सोमः सुकृत्यया महश्चिदभ्यवर्धत मन्दानवद्रुषायते कृतानीनस्य कर्ता चेतं तेजस्युतर्हणा ऋणा च धृष्णश्चायते आत्सोमगिन्द्रियोरसो वज्रः सहस्रसा भूवत् मुक्थं यदस्य जायते स्वयं कविर्विधर्तरि विप्रायरत्नमिच्छति यदि मर्मृज्यते धियाः शुशासतो रजेणां वाचेश्वर्वतामिव भरेषु जिग्जुषामसि तन्त्वा नृम्णानि बिभ्रतं सधस्थेषु महो दिवः चारुं सुकृत्यगे महे संवृक्तधृष्टमुख्यं महामाहिव्रतं मदम् शतं पुरोरुक्षणिम् अतस्त्वा रजिमभिराजानं सुक्रतो दिवः सुपर्णो अव्यथिर्भरत् विश्वस्मादित्स्वर्दृशे साधारणं रजस्तुरम् गोपावृतस्य बिर्भरत् अथाहिन्वानगिन्द्रियं जायो बहित्वमानशे अभिष्टिकृद्विचर्षणिः पवस्तवृष्टिमासु नोपामोर्मिन् दिवस्परि अयक्ष्मा बृहतीरिषाः तया आपवस्वधारजाजयागाव इहागमन्ने जन्याः स उपनो गृहम् घृतं पवस्वधारजायज्ञेषु देववीतमः अस्मभ्यं वृष्टिमापव सदा ऊर्जेव्या अव्ययं पवित्रं धावधारया देवासृणवह्निकम् पवमानो अशिष्य तद्रक्षांस्य पजङ्घनत् पत्नवद्रोचयन् रुचाः
उत्ते शुष्मा आसगीरते सिंधो ऊर्मेरीवस्वनः बाणस्य योदजापदिम् प्रसवेतमुदीरते तिस्रो वाचो मखस्युवाह यदव्यगेशिसा नवी अव्यो वारे परिप्रियं हरिं जिन्वन्त्यद्रिभिः पवमानं मधुश्च्युतम् आपवस्वमदिन्दमपवित्रं धारयाकवे अर्कस्य योनिवासदम् सपवस्वमदिन्दमगोभिरञ्जानो अक्तुभिः इन्दविन्द्राय पीतये अध्वर्यो अध्रिभिः सुतं सोमं पवित्र आसृज पुनीहीन्द्राय पातवे दिवः पीयूषमुत्तमं सोममिन्द्राय वज्रिणे सुनोता मधुमत्तमं तमत्यगिन्दो अन्धसो देवा मधोर्यश्नते पवमानस्य मरुताः त्वं हि सोमवर्धयन् सुतो मदाय भूर्णये दुशं स्तोतारमूतये अध्यर्ष विचक्षण पवित्रं धारया सुतः अभिवाज मुदश्रवाः परिद्युक्षः सनद्राजर्भरद्वाजं नो अन्धसा सुवानो अर्ष पवित्र आ तव प्रत्येभिरद्वाभिरव्यो वारे परिप्रियः सहस्रधारो यात्तना चतुर्नयस्तमीङ्खयेन्दो न दानमीङ्खय वधैर्वधस्तमीङ्खय निशुष्माविन्दवेषां पुरुहूतजनानां यो अस्माम् आदिदेशति शतन्न इन्द्रपूतिभिः सहस्रं वासुकीनां पवस्त्वमं हयद्रयिः उत्ते शुष्मा आसो अस्थूरक्षो भिन्दन्तो अद्रिवः मृतस्वजाः परिस्पृधाः अजानी जग्भिरोजसारथसङ्गे धने हिते स्तवा अभिभ्युषा हृदा अस्य व्रतानिनाधिषे पवमानस्य दूढ्या हृदगस्त्वा प्रतन्यति तं हिन्वन्तिमदच्युतं हरिं नदीषु वादिनम् इन्दुमिन्द्राय मत्सरम् अस्य प्रत्नावनद्युतं शुक्रं दुदुह्रे अह्रयः प्रयः सहस्रसा मृषिम् अयं सूर्यजिवोपदृगजं सरांसि धावति सप्तप्रवत आदिवम् अयं विश्वानि तिष्ठति पुनानो भुवनोपरि सोमो देवो न सूर्याः परिणो देववीतगे वाजा अङ्गर्षसि गोमतः पुरान इन्दविन्द्रयुः यमैयमन्नो अन्धसा पुष्टं पुष्टं परिस्रव सोमविश्वाकसौभगा इन्दो यथा तपस्तपो यथा ते जातमन्धसः निबर्हिषि प्रिये सदः उत नो गोविदश्वविप्लवस्व सोमान्धसा मक्षूत मेभिरहभिः योजिनाति न जीयते हन्ति शत्रूमभीत्य सपवस्वसहस्रजित् परिसोमरतं बृहदाशुः पवित्रे अर्षति विघ्नं रक्षांसि देवयुः यत्सोमो वाजमर्षति शतं धारा अपस्युवः इन्द्रस्य सक्षमा अभिशन् अभित्वायोषणो दश जारन्न कन्या अनुशत भृजसे सोमसातये त्वमिन्द्राय विष्णवे स्वातुरिं दोपरिस्रव नृं स्तोतृं पाह्यं हसः Thank you.
प्रतेधारा असस्त्यतो दिवो नयन्ति वृष्टयः अच्छावाजम् सहस्रिणम् अभिप्रजाडिकाव्या विश्वाचक्षाणो अर्षति हरिस्तुञ्जान आयुधा समर्वजान आयुभिर्भोराजे एव सुव्रतः शेनो नवंसुषीदति स नो विश्वा दिवो वसूतो पृथिव्या अधि पुनानगिन्दवाभर तरत्समन्दीधावतिधारा सुतस्यान्धसः तरत्समन्दीधावति वसुस्रावे एतमसूनां मर्तस्य देव्यवसः तरत्समन्दीधावति वसुस्रयोः पुरुषञ्चोरा सहस्राणि दद्महे तरत्समन्दीधावति आययो अस्त्रिंशतन्तना सहस्राणि च दद्महे तरत्समन्दीधावति पवस्वगोजितश्वजिद्विश्वजित्सो मरण्यजित् प्रजावद्रत्नमाभर पवस्वाद्भ्यो अदाभ्यः पवस्वौषधीभ्यः पवस्वधिषणाभ्यः त्वं सोमपवमानो विश्वानि दुरितातर कविः सीदनि बर्हिषि पवमानस्वर्विदो जायमानो भवो महान् इन्दो विश्वाँ अभिदासि प्रगायत्रेण गायत पवमानं वितर्षणिम् इन्दुं सहस्रचक्षसम् तन्त्वा सहस्रचक्षसमथो सहस्रभर्णसम् अतिवारमपाविशुः अतिवारान् पवमानो असिष्यदत्कलशाँ अभिधावति इन्द्रस्य हार्द्या विशन् इन्द्रस्य सोमराधतेषं पवस्वविचर्षणे प्रजावद्रेत आभर अया भीते परिस्रवयस्तागिन्दोपदेष्वा अवाहन्नपतीर्नव पुरः सद्य इच्छाधिगे दिवो दासायशम्बरम् अधत्यम् दुर्वशीयतुम् परिणो अश्वमश्वविद्गोपदिन्दो हिरण्यवत् क्षरा सहस्रिणीरिषाः पवमानस्य ते वयम् पवित्रमभ्युन्ततः हित्वमावृणीमहे एते पवित्रमूर्मयोभिक्षरन्ति धारय तेभिर्नः सोममृणय स नः पुनान आभाररयिं वीरवतीमिषम् ईशानः सोम विश्वताः एतमुत्यन्दशक्षिपो मृजन्ति सिन्धुमातरम् समादित्येभिरक्षत समिन्द्रेणोतवायुना सुतगेति पवित्र आ संसूर्यस्य रश्मिभिः स नो भगाय वाजवे पूष्णे पवस्वमधूमान् तारुमित्रे वरुणे च उच्चाते जातमन्धसो दिविशद्भूम्याददे उग्रं शर्म महिश्रवः येना विश्वा अन्यर्य आद्युम्नानि मानुषाणाम् त्रिषा आसन्तो वनामहे स न इन्द्रायगज वे वरुणारमरुद्भ्याः हरिवो वित्परिस्रव उपोषु जातमप्तुरङ्गोभिर्भङ्गम् परिष्कृतम् इन्दुम् देवा आयासिषुः तमिद्वर्धन्तु नो गिरो वत्सं संशश्वरीरिव यगिन्द्रस्य हृदं सनीः हर्षाणः सोमशङ्गवे धुक्षस्व पित्युषेमिषम् वर्धा समुद्रमुख्यम् पवमानो अजीजनद्युपश्चित्रम् न तन्यतुम् ज्योतिर्वैश्वानरम् बृहत् पवमानस्य तेरसो मदो राजन्नदुच्छुनः विवारमम् जामर्षति पवमानरसस्तव दक्षो विराजतिद्युमान् ज्योतिर्विश्वं स्वर्दृशे
यस्ते मदोवरेण्यस्तेनापमस्वान्धसा देवावीरघशंसः जग्भर्वृत्रमामित्रिजंसस्तर्वाजम् दिवे दिवे घोषाको अश्वसा आसि सम्मिष्टो अर्षो भवसोपस्थाभिर्नधेनुभिः सीदन्छेनो नयो निव सपवस्वय आविथेन्द्रम् वृत्राय हन्तवे दिवांसम् बहिरपः सुवीरा आसो वयन्धना जगे हेमसो ममीढ्वः पुनानो वर्धनो गिराः पोता आसस्तवावसास्याम वन्वन्त आमुराः सोमव्रतेषु जागृहि अपघ्नम् पवते मृधोपसोमो अराम्नः गच्छन्निन्द्रस्य निष्कृतम् महो नो राज आभरपवमानजहि मृधाः रास्वेन्दो वीरपद्यशाः नत्वा शतम् च नः कृतो राधो दित्सन्तमामीनम् यत्को दानो माखस्य से पवस्वेन्दो वृषाः सुतः कृधीनो यशसो जने विश्वापद्विषो जहि अस्य ते सख्ये वयम् तवेन्दोद्यम् न उत्तमे सा सह्याम प्रतन्यतः जाते भीमान्यायूधा तिग्मानि सन्ति दूर्वणे रक्षा समस्य नो निदः आसृग्रमिन्दवस्तिरः पवित्रमाशवः विश्वा अन्यभिसौभग विघ्नन्तो दुरिता पुरुषुगातो काय वाजिनः तमा आकृण्वन्तो अर्वते कृण्वन्तो वरिभोगभेऽभ्यर्षन्ति सुष्टुतिम् इळामस्मभ्यम् संयतम् असाव्यम् शुर्मदा यात्सु दक्षो गिरिष्ठाः श्येनो नयो निमासदत् शुभ्रमन्थो देववानमप्सु धूतो नृभिः सुतः स्वदन्तिका वः पयोभिः आदिमश्वन्महे तारोषु शुभन्नमृताय मध्योरसं सतवादे यास्ते धारा मधुश्च्युतो सृग्रमिन्द ऊतये ताभिः पवित्रमासदः सो अर्षेन्द्राय पीतये तिरोरोमा अन्यव्यया सीदन्यो नावनेष्वा त्वमिन्दो परिस्रवस्वादिष्ठो अङ्गीरोभ्यः हरिवो विद्घृतम् पयः अयम् वितर्षणिर्हितः पवमानः सते एतति न आप्यम् बृहत् एष वृषा वृषव्रतः पवमानो अशस्तिः करद्वसूनिदाशुषे आपवस्वतःस्त्रिणम् रजिङ्गो मन्दमश्विनम् पुरुश्चन्द्रम् पुरस्पृहम् एषस्य परिषिच्यते मृज्यमान आयुभिः पुरुगायः कविक्रतुः सहस्रोतिश्चतामघो विमानो रजसत्कविः इन्द्राय पवते मदाः गिराजात इह स्तुत इन्दुरिन्द्राय धीयते गिर्यो नावसतामीव पवमानस्रुतो नृभिः सोमो वाजमिवासरत् चमोषु शक्मनासदम् तन्त्री पृष्ठे त्रिबन्धुरे रथे युञ्जन्ति जातवे ऋषीणाम् सप्तधीतिभिः त्वम् सोतारोधनस्पृतवाशुम् वाजाय जातवे हरिम् घिनोत वाजिनम् आविशन् कलशम् सुतो विश्वा अर्षन् नभिसृजाः शूरो न गोषु तिष्ठति आतायिन्दो मदायकम् पयो दुहन्त्याजवः देवा देवेभ्यो मधु आनः सोमम् पवित्र आसृजता मधुमत्तमम् देवेभ्यो देवश्रुत्तमम् एते सोमा असृक्षत गृणानाश्रवसे महे मदिन्तमस्य धारया
अभिगव्या अनिवीतये नृन्नापूनानो अर्षसि सनत्वा यः परिस्रव उत नो गोपातीरिषो विश्वा अर्षपरिष्टुभाः नृणानो जमदग्निना पवस्व वाचो अग्रिगः सोम चित्राभिरूतिभिः अभिविश्वा अनिकाव्या तंसा मुद्रिया अपो अग्रियो वाच ईरगन् पवस्व विश्वमेजज तुभ्येमा भुवना कवे महिम्ने सोमतस्थिरे तुभ्यमर्षन्ति सिन्धवः प्रदे दिवो न वृष्टयोधारा आयन्त सश्चताः अभिशुक्रामुपस्थिरम् इन्द्रागेन्दुम् पुनीतनोऽग्रम् दक्षायसादनम् ईशानम् वीतिराधसम् पवमानरतः कविः सोमः पवित्रमासदत् दधस्तोत्रे सुवीर्यम् आपवस्ततःस्त्रिणम् रयिम् सोम सुवीर्यम् अस्मे श्रवांसि धारय इषमोर्जन् च पिन्म सगिन्द्राय मत्सरिन्तमः चमोश्वानिशीदसि सुत इन्द्राय विष्णवे सोमः कलशे अक्षरत् मधुमाङ्गस्तु वाजवे एते आसृग्रभाषवो जिह्वरांसि बभ्रवाः सोमारतस्य धारया इन्द्रम् वर्धन्तो अप्तुरः कृण्वन्तो विश्ववार्यम् अपघ्रन्तो अराम्नः सुता अनुस्वमारजोऽभ्यर्षन्ति बभ्रवाः इन्द्रम् गच्छन्तगिन्दवः अजापवस्वधारजाजजा सूर्यमरोदयः मानो मानुषीरपः अयुक्तशूरगेत शम्पवमानो मनावधि अन्तरिक्षेण जातवे उतत्या हरितो दशसूरो अयुक्तजातवे इन्दुरिन्द्रगिति ब्रुवन् परीतो वाजवे सुतम् गिर इन्द्रायमत्सरम् अन्तो वारेषु सिञ्चत पवमानपितारजिभस्मभ्यम् सोमदुष्टरम् यो दूनाशो वनश्यत अभ्यर्षसहस्त्रिणम् रजिङ्गोमन्तमश्विनम् अभिवाजमुतश्रवाः सोमो देवो न सूर्योद्रिभिः पवते सुतः तथा नः कलशेरसम् एते धामान्यार्या शुक्रारतस्य धारया वाजङ्गोमन्तमक्षरन् सुता इन्द्राय वज्रिणे सोमा सोदध्या शिरः पवित्रमत्यक्षरम् मधुमत्तमो रागे अर्ष पवित्र आ मदोजो देववीतमः तमी मृजन्ताजवो हरिम् नदेषु वाजिनम् इन्दुमिन्द्राय मत्सरम् आपवस्वहिरण्यभदश्वा वत्सोमवीरवत् वाजङ्गोमन्तमाभर परिवाचेन वा जयुमं यो वारेषु सिञ्चत इन्द्राय मधुमत्तमम् कविम् रेजन्ति मर्जम् देभिर्विप्रा अवस्यवाः वृषाकनिक्रदर्शति कृषणम् देभिरप्पुरम् सोममृतस्य धारया मते विप्राः समस्वरन् पवस्वदेवायुषगिन्द्रम् गच्छतु ते मदाः
वाजुमारोह धर्मणा पवमाननितो ओषसे रहिंसो मश्रवायम् ऋयः समुद्रमावीश अपघ्नन् पवसे मृधः क्रतुवित्सो ममत्सरः नुदस्वादे एव युञ्जनम् पवमाना असृक्षत सोमा अश्वक्रा सगिन्दावः अभिविश्वा निकाम्या पवमाना स आशवशुभ्रा असृग्रमिन्दवः हन्तो विश्वा अपद्विषाः पवमाना दिवस्पर्यन्तरिक्षादसृक्षत पृथिव्या अधिसा नवी पुनानस्सो वधारगेन्दो विश्वा अपसृथाः जहि रक्षा अंसि सुक्रतो अपघ्नन्सोमरक्षसोऽभ्यर्षकनिक्रदत् जमन्तं शुष्ममुत्तमम् अस्मे वसूनिधारय सोम दिव्यानि पार्थिवा इन्दो विश्वा अनिवार्य सोमद्युमासि वृषा देववृषव्रतः वृषा धर्माणि दधिषे वृष्णस्ते वृष्णं सपो वृषापनं वृषामदाः सत्यं वृषन् वृषेदसि अश्वो न चक्रतो वृषा सङ्गागिन्दो समर्वतः विनो रागे दुरो वृधि असृक्षत प्रवाजिनो गृव्या सोमासो अश्वजा शुक्रासो वीरजाशवः शुम्भमा नारदायुभिर्वृज्यमा नागभस्त्योः पवन्ते वारे अव्यये ते विश्वा दाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तामान्तरिक्षा पवमानस्य विश्वविप्रते सर्गा असृक्षत सूर्यस्येव न रश्मयाः केतुं कृण्वन्ति वस्परि विश्वा रूपाभ्यर्षसि समुद्रस्सोमपिन्वसे इन्द्रानो वाचमिष्यसि पवमानविधर्मणि अक्रान् देवो न सूर्याः इन्दुः पविष्टचेतनः प्रियः कवीनां मती सृजदश्वं रथीरिव ऊर्मिर्यस्ते पवित्र आदे वावीः पर्यक्षरत् सीदन् ऋतस्य यो निमा स नो अर्षपवित्र आमदो यो देववीतमः इन्दविन्द्राय पीतये इषेपवस्वधारय वृज्यमानो मनीषिभिः इन्दो रुचाभिगाहिः पुनानो वलीवस्कृध्योर्जञ्जनाय गिर्वणः हरे सृजान आशिरम् पुनानो देववीतय इन्द्रस्य जाहि निष्कृतम् यता नो वाजिभिर्यतः प्रहिन् वानासगिन्दवोच्छा समुद्रपाशवः धिया जूता असृक्षत मृजानास आयवो वृथा समुद्रमिन्दवः अग्मन् ऋतस्य यो निमा परिणो याष्टस्मयुर्विश्वा वसून्योजसा पाहि नः शर्म भीरवत् विमातिवह्निरेतशः पदयो जानऋक्मभिः प्रगच्छ मुद्र आहीतः आयद्योनिम् हिरण्ययमाशुर्वृतस्य सीदति जहात्यप्रचेतसः अभिवेना आनुषते यक्षन्त्यप्रचेतसः मज्जन्त्यभिचेतसः इन्द्रायेन्दो मरुत्वते पवस्वमधुमत्तमः ऋतस्य योनि मासदम्
तम् त्वाभिप्रावचो विदः परिष्कृण्वन्ति मेधसाः सं त्वा आमृजन्त्यायवाः रसन्ते मित्रो अर्यवा पिबन्ति वरुणः कवे पवमानस्य मरुताः त्वम् सोमविपश्चितम् पुनानो वाचमिष्यसि इन्दो सहस्रभर्णसम् उतो सहस्रभर्णसं वाचम् सोममखस्युवम् पुनानगिन्दवाभर पुनानगिन्दवेषाम् पुरुहूतजनानाम् प्रियः स मुद्रमावीश विद्युतत्यरुचापरिष्टो भन्त्या कृपा सोमाश्चुक्रागवा आशिरः वानो हेतृभिर्यत आवाजम् वाज्यक्रमीत् सीदन्तो वनुषो यथा रथक्सो मस्वस्तगे सञ्जग्मानो दिवः कविः पवस्व सूर्यो दृशे न्ति सूरमुस्रयस्वसारोजामयस्पतिम् महामिन्दुम् महीयुवाः पवमानरुचारुचा देवो देवेभ्यस्परि विश्वापसून्यावीश आपवमानसुष्कृतिम् वृष्टिम् देवेभ्यो दुवाः इषेपवस्वसंयतम् ृषाह्यसि भानुना आद्यमन्दम् पाहवामहे पवमानस्वाध्याः आपवमत्व सुवीर्यम् मन्दमानस्वायुध इहोऽश्विन्दवागहि यदद्यः परिषिच्यसे मृज्यमानो गभस्त्योः तृणा सधस्थमश्नुषे सोमा आयव्यश्ववत्पवमानाय गायत महे सहस्रचक्षसे यस्य वर्णम् मधुश्च्युतम् हरिम् हिन्वन्द्यद्रीभिः इन्दुमिन्द्राय पीतये तस्य देवाजिनो वयम् विश्वाधनानि जग्जुषाः सखित्वमावृणीमहे ऋषापवस्वधारय मरुत्वते च मत्सरः विश्वादधा नवोजसा तन्त्वा धर्तारमोण्यो पवमानस्पर्दृशम् हिन्देवाजेषु वाजिनम् अयाचित्तो विपानया हरिः पवस्वधारय त्रिजम् वाजेषु चोदय आनागिन्दो महीमिषम् पवस्व विश्वदर्शतः अस्मभ्यम् सोमगातुवित् आकलशा अनुशतेन्दो धाराभिरोजसा केन्द्रस्य पीतये विष यस्य ते मध्यम् रसम् तीव्रम् दुहन्त्यद्रीभिः सपवस्वाभिमातिः राजा मेधाभिरीयते पवमानो मनावधि अन्तरिक्षेण यातवे आनागिन्दोषतग्विनङ्गपाम् पोषम् स्वश्व्यम् महाभगत्तिमूतये कानस्सोमसहोजुवो रूपन्नवर्चसे भर पुष्पाणो देववीतये हर्षासो मध्यमत्तमोभिद्रोणा निरोरुवत् सीदन् छेनो नयो निमा अप्सा इन्द्राय वायवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णवे विषम् तोकाय नो दधदस्मभ्यम् सोम विश्वताः आपवस्वतःसृणम् ये सोमासः परावतिगे अर्भावति संविरे ये वादशर्यणावति य आर्जिके सुकृत्वा सुगे मध्ये पस्त्याराम् ये वादनेषु पञ्चसु
तेनो वृष्टिम् दिवस्परिपवन्तामा सुवीर्यम् सुवाना देवा सगिन्दवः पवते हर्यतो हरिर्गृणानो जपदग्निना शृण्वानो गोरधित्वजे प्रशुक्रासो वजोजुवो जिन्वानासो न सप्तयः सेनाना अप्सुमृञ्जत तन्त्वा सुतेष्वा भुवो जिन्विरे देवता तगे सपवस्वानया रुचा ता ते दक्षम् वयो भुवं वह्नि मध्या वृणीमहे पान्तवापुरुस्पृहम् आमन्त्रमावरेण्यभाविप्रभावनीषिणम् पान्तमापुरुस्पृहम् आरयिमासु चेतु नमासु क्रतो तनूष्वा पान्तमापुरुस्पृहम् पपस्वविश्वचर्षणेऽभि विश्वानिकाव्या सखा सखिभ्यगीड्याः ताभ्याम् विश्वस्य राजसिगे पवमानधामनि प्रतीचि सोमतस्थतुः परिधामा निजानि ते त्वम् सोमासि विश्वताः पवमादऋतुभिः कवे पवस्वजनगन्निशोभि विश्वा निवार्या सखा सखिभ्य ऊतये तव शुक्रासो अर्चयो दिवःपृष्ठे वितन्वते मगपित्रम् सोमधामभिः तवे मे सप्त सिन्धवः प्रशिशम् सोमसिस्रते तुभ्यम् धावन्ति धेनवः पसो मया हिधारया सुत इन्द्राय मत्सरः तथा नो अक्षीतिस्रवाः समुत्पादेभिरस्वरम् हिन्वतेः सप्तजामजाः विप्रमाजा विवस्वतः विजन्ति त्वासमग्रुवो व्ये जीरावधिष्वणि रे भोयतज्य सेवने पवमानस्य ते कवे वाजिन् सर्गा असृक्षत अर्वन्तो न श्रवस्य वाः अच्छाकोशम् मधुश्च्युतमसृघ्रम् वारे अव्यये अवा वसन्तधीतयः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवः अग्मन्नृतस्य यो निवा प्रणागिन्दो महेरण आपो अर्षन्ति सिन्धवः यद्वोभिर्वासगिष्यसे अस्य ते दक्षे वयमि यक्षन्तस्तोतयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टगे महेशो मनृचक्षसे ऐन्द्रस्य जठरे विष महाङ्गासि सोमज्येष्ठ उग्राणामिन्दोजिष्ठः युद्धासञ्छश्वज्जिगेथ यमुग्रेभ्यश्चितो जीयाञ्छूरेभ्यश्चिच्छूरतरः भूरिदाभ्यश्चिन्मंहीयान् पुंसो वसुरगेशस्तोकस्य ताता तनूनाम् वृणीमहे सख्याय वृणीमहे गुज्याय कघ्न आयुंशिपवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुना अग्निर्षिपवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागजम् अग्ने पवस्वस्वपा अस्मे वर्चः सुवीर्यम् दधद्रगिम् मयि पोषम् पवमानो अतिस्रुतोऽभ्यर्षति सुष्पतिम् सूरो न विश्वदर्शतः समर्व्रजान आयुभिः प्रयस्वान् प्रजसेहितः इन्दुरत्यो विचक्षणः पवमानऋतम् बृहच्छुक्रम् ज्योतिरजीजनत् कृष्णातमांसि जङ्घनत् पवमानस्य जङ्घ्नतो हरेश्चन्द्रासक्षत
जिरा जिरशो ओचिषः पवमानो रथीतमः शुभ्रेभिः शुभ्रशस्तमः हरिश्चन्द्रो मरुद्गणः पवमानोऽष्णवद्रश्मिभिर्वाजसातमः दधः स्तोत्रे सुवीर्यम् प्रसुवानगिन्दुरक्षाः पवित्रमत्यव्ययम् पुनानगिन्दुरिन्द्रमा एष सोमो अधित्पतिगमा अङ्क्रीणत्यद्रीभिः इन्द्रम् मदा यजोहुवत् यस्य तेज्यम् न वत्पयः पवमानाभृतम् दिवः तेन नो मृळजीवसे रजुर्मन्द्रवो ज्येष्ठो अध्वरे पवस्वमम् हयद्रयिः त्वम् सुतो नृपादनो दधन्वान्मत्सरिन्तमः इन्द्राय सूरिरन्धसा त्वम् शुष्पाणो अद्रिभिरभ्यर्षकनिक्रदत् युवन्तम् शुष्पमुत्तमम् इन्दुर्हिन्वानो अर्षति तिरोवारा अण्यव्यजा हरिर्वाजमतिक्रदत् किन्दो व्यव्यमर्षसि विश्रवा अंसि विसौभगा विवाजा अंसो भगोमतः आनागिन्दो शतग्विनम् रयिङ्गो मन्दमश्विनम् भरा आसोमसहस्रिणम् पवमाना सगिन्दवस्तिरः पवित्रमाशवाः इन्द्रय्यामेभिराशत रघुः सोम्यो रसगिन्दुरिन्द्राय पूर्व्यः आयुः पवत आयवे हिन्वन्ति सूरवस्रायः पवमानम् अधिष्ठुतम् अभिगिरासमस्मरन् अभितानो अजाश्वः कोशायापनियामनि आभक्षत्कन्या आसुनः अयम् सोमः कपर्दिने घृतम् न पावते मधु आभक्षत्कन्या आसुनः अयन्त आघृणे सुतो घृतम् न पावते शुचि आभक्षत्कन्या आसुनः वाचो जन्तुः कवीनाम् पवस्व सोमधारया देवेषु रत्नधा आसि आकलशेषु धावतिश्चेनो ब्रह्मविगाहते अभिद्रोणाकनिक्रदत् परिप्रसो मते ससो सर्जिकलशे सुतः श्येनो न तत्तो अर्षति पवस्व सोममन्दयन्निन्द्रायमधूमत्तमः असर्ग्रम् देववीतगेव जयन्तो रथा इव ते सुतासो मदिन्तमा शुक्रवाजमातृक्षत ग्राह्णा तन्नो अभिष्टो तत्पवित्रम् सोमगच्छसि दधः स्तोत्रे सुवीर्यम् एष तृन्नो अभिष्टूतः पवित्रमतीगाहते रक्षोहावारमव्ययम् यदन्ति यच्च दूरकेभ्यजम् विन्दति वामिह पवमानमितजहि पवमानः सो अद्य नः पवित्रेण वितर्षणिः यः पोतादपूनातुनः यत्ते पवित्रमर्चिष्यग्ने विततमन्तरा ब्रह्मतेन पुनीहिनः यत्ते पवित्रमर्त्यवदघ्ने तेन पुनीहिनः ब्रह्मसवैः पुनीहिनः उभाभ्याम् देवसवितः पवित्रेण सवेन च वाम् पुनीः विश्वताः त्रिविश्वम् देव सवितर्वरिष्ठैः सोमधामभिः अग्ने दक्षैः पुनीहिनः पुनन्तु माम् देव जनाः पुनन्तु वसवो धिया विश्वे देवाः पुनीतमाजात वेदः पुनीहि मा प्रप्यायस्व प्रस्यन्दस्व सोमविश्वेभिरम् शुभिः देवेभ्य उत्तमम् हविः उपप्रियम् पनिप्नतम् युवा नमाहुतीवृथम् अगन्मविभ्रतो नमाः अलायस्य परशुन्ननाशतमापरस्वदेव सोम आकुञ्चि देवदेव सोम
ृषिभिः सम्भृतम् रसम् सर्वम् सपूतमश्नादिस्वतितम् मातरिष्वना पाववानीर्यो अध्येतृषिभिः सम्भृतम् रसम् तस्मै सरस्वती दुहे क्षीरम् सर्पिर्मधूरकम् स्वस्त्ययने सुदुघाघृतश्च्युताः ऋषिभिः सम्भृतो रसो ब्राह्मणेष्वमृतम् हितम् पापमानीर्दिशन्तु न इमम् लोकमथो अमुम् कामान् समर्थयन्तु नो देवैर्देवैः समाहिताः येन देवाः पवित्रेणात्मानम् पुनते सदा तेन सहस्रधारेण पापमान्यः पूनन्तु माम् राजापत्यम् पवित्रम् शतोद्यावम् हिरण्मयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सो स्वस्त्या वरुणः समीत्या यमो राजा प्रदृढाभिः पुनातु मा जातवेद ऊर्जयन्त्या पुनातु ऋषयस्तु तपस्ते पुःसर्वे स्वर्गजिगीषवः तपन्तस्तपसोऽग्रेण पापमानीर्वृचो ब्रुवन् यन्मे गर्भे वसतः पापमुग्रं यच्चायमानस्य च किञ्चिदन्यत् जातस्य च यच्चापि च वर्धतो मे तत्त्वापमानीभिरहं पूरामि मातापित्रोर्यन्न कृतं वचो मेजस्थावरं जङ्गम मा बभूव विश्वस्य तत्र हृषितं वचो मे तत्त्वापमानीभिरहं पूनामि गोघ्रात्तस्करत्वास्त्रीवधाद्यच्च किल्बीषम् पापकं च चरणेभ्यस्तत्त्वापमानीभिरहं पूनामि ब्रह्मवधात्सुरापानात् स्वर्णस्ते याद्वृषलिगमनमैथुनसङ्गमात् गुरोर्दाराधिगमनाच्च तत्त्वापमानीभिरहं पूनामि बालघ्रान्मातृपितर्वधात् भूमितस्करात् सर्ववर्णगमनमैथुनसङ्गमात् पापेभ्यश्च प्रतिग्रहात् सद्यः प्रहरति सर्वदुष्कृतम् तत्पापमानीभिरहं पूनामि क्रयविक्रयाद्योनिदोषात् भक्षाद्भोज्यात् प्रतिग्रहात् असम्भोजनाच्चापि नृशंसम् तत्पापमानीभिरहं पूनामि दुर्यष्टम् दुराधीतम् पापम् यच्चाज्ञानतो कृतम् अयाजिताश्चासंज्ञाज्ञास्तत्त्वापमानीभिरहं पूनामि अमन्त्रमन्दम् यत्किञ्चिद्धूयते च हुताशने संवत्सरकृतम् पापम् तत्त्वापमानीभिरहं पूनामि मृतस्य यो न यो मृतस्य धाम विश्वा देवेभ्यः पुण्यगन्धाः तान आपः प्रवहन्तु पापम् शुद्धा गच्छामि सुकृतामलोकम् तत्त्वापमानीभिरहं पूनामि पापमानी स्वस्त्यजनीर्याभिर्गच्छति नान्दनम् पुण्यांश्च भक्षान् भक्षयत्यमृतत्वम् च गच्छति पावमाने पितॄन् देवान् ध्याजेभ्यश्च सरस्वती पितॄस्तस्योपवर्तेत क्षीरम् सर्पिर्मधूदकम् पावमानम् परम् ब्रह्म शुक्रम् ज्योतिः सनातनम् तुषींस्तस्योपतिष्ठेत क्षीरम् सर्पिर्मधूदकम्
पावमानं परं ब्रह्म ये पठन्ति मनीषिणः सप्त जन्म भवेद्विप्रोधनाड्यो वेदपारगः दशोत्तराणृतांश्चैव पापमानीशतानि षट् एतज्जुः पञ्जपेन्मन्त्रम् घोरमृत्युभयं हरेत् एतत् पुण्यम् पापहरम् रोगमृत्युभयापहम् पठताम् शृण्वतांश्चैव ददाति परमाङ्गतिम् शतधारमुत्समक्षीयमाणम् विपश्चितम् पितरम् वक्त्वानाम् मेणिम् वदन्तम् पित्रोरुपस्थेतम् रोदसी पिप्रतम् सत्यवाचम् ऋचो अक्षरे परमे व्यो मन्यस्मिन् देवाधिविश्वे निषेदुः यस्तन्न वेद कृता करिष्यति यगित्तद्विदुस्त इमे समासते शान्ता पृथिवी शिवमन्तरिक्षम् द्यौर्नो देव्यभयन्नो अस्तु दिश प्रदिश उद्दिशो न आपो विद्युतः परीपान्तु सर्वतः शान्तिः शान्तिः शान्तिः।